హరి ఓం. శ్రీమన్నారాయణేమో 45వ దశకము, శ్రీకృష్ణుని బాల్య క్రీడలు. అయి సబల మురారే పాణిజాను ప్రచారైః, అయి సబల మురారే పాణిజాను ప్రచారైః, కిమపి భవన భాగాన్ భూషయంతౌ భవంతౌ, కిమపి భవన భాగాన్ భూషయంతౌ భవంతౌ, చలిత చరణ కంజౌ మంజు మంజీర, చలిత చరణ కంజౌ మంజు మంజీర, సింజాశ్రవణ కుతక భాజౌ చేరతుశ్చారు వేగాత్, సింజాశ్రవణ కుతక భాజౌ చేరతుశ్చారు వేగాత్. అయి సబల మురారే పాణిజాను ప్రచారైః, కిమపి భవన భాగాన్ భూషయంతౌ భవంతౌ, చలిత చరణ కంజౌ మంజు మంజీర సింజా శ్రవణ కుతక భాజౌ చేరతుశ్చారు వేగాత్. మృదు మృదు విహసంతా ఉన్మిషద్దంతవంతౌ, మృదు మృదు విహసంతా ఉన్మిషద్దంతవంతౌ, వదన పతిత కేశౌ దృశ్య పాదాబ్జ దేశౌ, వదన పతిత కేశౌ దృశ్య పాదాబ్జ దేశౌ, భుజగళిత కరాంత వ్యాలగత్ కంకణాంకౌ, భుజగళిత కరాంత వ్యాళగత్ కంకణాంకౌ, మతి మహరతముచ్చైః పశ్యతాం విశ్వనృణాం, మతి మహరతముచ్చైః పశ్యతాం విశ్వనృణాం. మృదు మృదు విహసంతా ఉన్మిషద్దంతవంతౌ, వదన పతిత కేశౌ దృశ్య పాదాబ్జ దేశౌ, భుజగళిత కరాంత వ్యాలగత్ కంకణాంకౌ, మతి మహరతముచ్చైః పశ్యతాం విశ్వనృణాం. అనుసరతి జనౌఘే కౌతుక వ్యాకులాక్షే, అనుసరతి జనౌఘే కౌతుక వ్యాకులాక్షే, కిమపి కృత నినాదం వ్యాహసంతౌ ద్రవంతౌ, కిమపి కృత నినాదం వ్యాహసంతౌ ద్రవంతౌ, వళిత వదన పద్మం పృష్ఠతో దత్త దృష్టి, వళిత వదన పద్మం పృష్ఠతో దత్త దృష్టి, కిమివ న విదధాతే కౌతుకం వాసుదేవా, కిమివ న విదధాతే కౌతుకం వాసుదేవా. అనుసరతి జనౌఘే కౌతుక వ్యాకులాక్షే, కిమపి కృత నినాదం వ్యాహసంతౌ ద్రవంతౌ, వళిత వదన పద్మం పృష్ఠతో దత్త దృష్టి, కిమివ న విదధాతే కౌతుకం వాసుదేవా. ద్రుతగతిషు పతంతా ఉద్ధితౌ లిప్తపంకౌ, ద్రుతగతిషు పతంతా ఉద్ధితౌ లిప్తపంకౌ, దివి మునిభిరపంకైః సస్మితం వంద్యమానౌ, దివి మునిభిరపంకైః సస్మితం వంద్యమానౌ, ద్రుతమథ జననీభ్యాం సానుకంపం గృహీతౌ, ద్రుతమథ జననీభ్యాం సానుకంపం గృహీతౌ, ముహురపి పరిరబ్ధౌ ద్రాగ్యువాం చుంబితౌ చ, ముహురపి పరిరబ్ధౌ ద్రాగ్యుహం చుంబితౌ చ. ద్రుతగతిషు పతంతా ఉద్ధితౌ లిప్తపంకౌ, దివి మునిభిరపంకైః సస్మితం వంద్యమానౌ, ద్రుతమథ జననీభ్యాం సానుకంపం గృహీతౌ, ముహురపి పరిరబ్ధౌ ద్రాగ్యువాం చుంబితౌ చ. स्नुतकुचभरमङ्के धारयन्ती भवन्तम्। स्नुतकुचभरमङ्के धारयन्ती भवन्तम्। तरलमति यशोदा स्तन्यदा धन्यधन्या। तरलमति यशोदा स्तन्यदा धन्यधन्या। कपटपशुप मध्ये मुग्धहासाङ्कुरं ते। कपटपशुप मध्ये मुग्धहासाङ्कुरं ते। दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष। दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष। स्नुतकुचभरमङ्के धारयन्ती भवन्तम्। तरलमति यशोदा स्तन्यदा धन्यधन्या। कपटपशुप मध्ये मुग्धहासाङ्कुरं ते। दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष। तदनुचरणचारी दारकैः साकमारात्। तदनुचरणचारी दारकैः साकमारात्। निलयततिषु खेलन् बालचापल्यशाली। निलयततिषु खेलन् बालचापल्यशाली। भवनसुखबिडालान् वत्सकांश्चानुधावन्। भवनसुखबिडालान् वत्सकांश्चानुधावन्। कथमपि कृतहासैर्गोपकैर्वारितो भूः। कथमपि कृतहासैर्गोपकैर्वारितो भूः। तदनुचरणचारी दारकैः साकमारात्। निलयततिषु खेलन् बालचापल्यशाली। भवनसुखबिडालान् वत्सकांश्चानुधावन्। कथमपि कृतहासैर्गोपकैर्वारितो भूः। हलधरसहितस्त्वं यत्र यत्रोपयातो। हलधरसहितस्त्वं यत्र यत्रोपयातो। विवसपतितनेत्रास्तत्र तत्रैव गोप्यः। विवसपतितनेत्रास्तत्र तत्रैव गोप्यः। विगलितगृहकृत्या विस्मृतापत्यभृत्याः। विगलितगृहकृत्या विस्मृतापत्यभृत्याः। मुरहर मुहुरत्यन्ताकुला नित्यमासन्। मुरहर मुहुरत्यन्ताकुला नित्यमासन्। हलधरसहितस्त्वं यत्र यत्रोपयातो। विवशपतितनेत्रास्तत्र तत्रैव गोप्यः। विगलितगृहकृत्या विस्मृतापत्यभृत्याः। मुरहर मुहुरत्यन्ताकुला नित्यमासन्। प्रतिनवनवनीतं गोपिका दत्तमिच्छन्। प्रतिनवनवनीतं गोपिका दत्तमिच्छन्। कलपदमुपगायन् कोमलं क्वापि नृत्यन्। कलपदमुपगायन् कोमलं क्वापि नृत्यन्। सदय युवति लोकैरर्पितं सर्पिरश्नन्। सदय युवति लोकैरर्पितं सर्पिरश्नन्। क्वचन नव विपक्वं दुग्धमप्यापिबस्त्वं। क्वचन नव विपक्वं दुग्धमप्यापिबस्त्वं। प्रतिनव नवनीतं गोपिका दत्तमिच्छन्। कलपदमुपगायन् कोमलं क्वापि नृत्यन्। सदय युवति लोकैरर्पितं सर्पिरश्नन्। क्वचन नव विपक्वं दुग्धमप्यापिबस्त्वं। मम खलु बलिगेहे याचनं जातमास्ताम्। मम खलु बलिगेहे याचनं जातमास्ताम्। इह पुनरबलानामग्रतो नैव कुर्वे। इह पुनरबलानामग्रतो नैव कुर्वे। इति विहितमतिः किं देव सन्त्यद्य याच्नाम्। इति विहितमतिः किं देव सन्त्यज्य याच्नाम्। दधिघृतमहरस्त्वं चारुणा चोरणेन। दधिघृतमहरस्त्वं चारुणा चोरणेव। मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे। इति विहितमतिः किं देव सन्त्यज्य याच्नाम्। दधिघृतमहरस्त्वं चारुणा चोरणेन। तव दधिघृतमोषे घोषयोषा जनानाम्। तव दधिघृतघोषे घोषयोषा जनानाम्। अभजत हृदि रोषो नावकाशं न शोकः। अभजत हृदि रोषो नावकाशं न शोकः। हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वम्। हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वम्। समम शमय रोगान् वातगेहाधिनाथ। समम शमय रोगान् वातगेहाधिनाथ। तव दधिघृतमोषे घोषयोषा जनानाम्। अभजत हृदि रोषो नावकाशं न शोकः। हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वम्। समम शमय रोगान् వాతగేహాధినాథ. శ్రీకృష్ణుని బాల్య క్రీడలు అను 45వ దశకము సమాప్తము. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద. హరి ఓం.